अग्रिमः अग्रिमं भाषणं भवेत् बुद्धदेव घोष महोदयानां तत्र वेदान्तरामायणस्य विषये। तत्र बुद्धदेव घोष महोदयाः एकक्षणम् महोदयानां विषये किञ्चित् आदौ बुद्धदेव घोष महोदयाः अद्वैत वेदांत शास्त्रे तस्य स्नातकोत्तर पदवी MA वर्तते। तस्मिन् विषये एव तस्य MA संस्कृत पदव्यां तत्र वैशिष्ट्यं तु अद्वैत वेदांत शास्त्रे। अनन्तरं रामकृष्ण मिशन विवेकानंद एजुकेशनल रिसर्च इंस्टिट्यूट मध्ये MPhil अपि क्षम्यतां तत्रैव तस्य अध्ययनं सञ्जातं स्नातकोत्तर पदव्यर्थम्। अधुना MPhil कुर्वन् अस्ति अथवा प्रायशः क्षम्यतां तत्रापि समापितवान् इति दृश्यते MPhil। प्रोफेसर रामसुब्रह्मण्यम अपि च प्रोफेसर मल्हर कुलकर्णी तयोः अधीने MPhil समाप्य अधुना शोधकार्यं कुर्वन् वर्तते। चिन्मय प्रत्यक्षवाद इति अद्वैत सिद्धांत ग्रन्थस्य विषये तस्य लेखकः भवति अनिर्भान् महोदयाः। तर्हि तस्य ग्रन्थस्य विषये अधुना महोदय बुद्धदेव घोष महोदयाः शोधनकार्यं कुर्वन् वर्तते। यद्यपि तस्य अन्य क्षेत्रं वर्तते विज्ञानक्षेत्रम् इति, यतः गेट् इति काचन परीक्षा भारते भवति। तत्र समग्र भारतदेशे 46 स्थानं प्राप्तवान् इति दृश्यते। तथापि यथा अत्र अनेके वर्तन्ते तेषां प्रायशः व्यवसायः अथवा प्रथमं मुख्यं कार्यम् अन्यत् स्यात्, परन्तु संस्कृते महती आसक्तिः वर्तते इति कारणात् अत्र एतादृशं कार्यं शोधनम् अपि क्रियते इति दृश्यते। तर्हि वेदान्तरामायणम् इति तदाधार्य महोदयस्य मुखात् इदानीं वयं शृणुमः। धन्यवादाः। प्रायः मम ध्वनिः श्रूयते, यदि न श्रूयते तर्हि कृपया उच्यताम्। धन्यवादः। अद्य वेदान्तरामायणविषये किञ्चित् वदामि, किञ्चित् मङ्गलाचरणं करोमि। ओम श्री गुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येन्माक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुभागुं स्वस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति नो इन्द्रो वृद्धश्रवाः, स्वस्ति नो पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। धन्यवादाः सर्वेषां कृते। अधुना मया वेदान्तरामायणम् एकं स्वल्प ज्ञातम् एकं ग्रन्थम् आधारीकृत्य किञ्चित् वच्मि। यत् महोदयेन उक्तं तत्र आदौ यत् मम विषयः वेदान्तमिति तदेव मम रुचि नाम तत्रैव मम रुचिः विद्यते। अपि च शाङ्करभाष्यम् इत्यादिषु मम कार्यम् अपि वर्तते। तस्मात् रामायणम् इत्येव अत्र निर्धारित विषयः नाम केन्द्रीभूतः विषयः सेंट्रल थीम इति श्रुत्वा मया अस्य ग्रन्थस्य विषये किञ्चित् वच्मि इति चिन्तितवान्। अयं ग्रन्थः वेदान्तरामायणम् इति बहु पुरातनः इति न वर्तते। 20 शतके एव क्रिस्ताब्द प्रायः 1914 क्रिस्ताब्दे एव अस्य निर्माणं जातं महाराष्ट्रप्रदेशे। अपि च अत्र प्रश्नः अस्माकं शास्त्रे एवं भवति अधिकारादीनाम् आदौ परिचयः कर्तव्यं भवति। तर्हि वेदान्तरामायणम् इति ग्रन्थस्य अधिकारिणः सर्वे एव येऽपि
वेदान्तं विपठिष्यवः ते एव सर्वे अपि अत्र अधिकारिणः सन्ति। अपि च अस्य ग्रन्थस्य प्रयोजनरूपेण अस्य लेखकः एव वदति। अग्रिमे वयं पश्यामः तत्र अस्ति यत् वेदान्ततत्त्वं सर्वैः न बुध्यते, तस्मात् यच्च बुध्यते नाम कथादिक्रमेण रामायणादिक्रमेण यच्च सर्वैः ज्ञायते तन्मुखेनैव वेदान्ततत्त्वस्य अवबोधनम् अस्य प्रयोजनं ग्रन्थस्य। तस्मात् रामायणस्य घटनाक्रमेण तन्मुखेन वेदान्ततत्त्वस्य यथा अवबोधः स्यात् इति ये इच्छन्ति तेषां कृते अयं ग्रन्थः। अधुना प्रश्नो भवति यत् वेदान्तम् इति भिन्नं शास्त्रम् इति बहूनां मनसि अस्ति। यतोहि उक्तं यत् वेदान्तं नाम उपनिषत् प्रमाणं तदुपकारिणी शारीरकसूत्रादीनि च। अत्र वेदान्तं नाम मुख्यतया तु उपनिषद् एव यत्र प्रमाणरूपेण वर्तते, परन्तु तत्र एव एतदपि उक्तं यत् शारीरकसूत्रादीनि आदिपदमपि विद्यते। तेन शारीरकसूत्रं गीतादि ग्रन्थम् इत्यादिकं सर्वेषां ग्रहणम् इति उच्यते विद्वद्मनोरञ्जिनी टीकायां। तस्मात् अत्र रामायणस्य अत्र आदिपदेन ग्रहणं भवति वा? परम्परायाम् एवं न दृश्यते। अस्माकं तत्र गुरुशिष्यपरम्परायां रामायणस्य किञ्चित् एवं बहु वेदान्ततत्त्वं तत्र प्राप्यते, तद्विषये आलोचनम् इत्यादिकं न दृश्यते, नैव दृश्यते। परन्तु अस्यापि वेदान्ततत्त्व अवबोधनाय बहु नाम सम्यक्तया प्रतिपादनाय अस्य गुरुत्वमेव वर्तते इति वचनमेव साधु। कथं? यतोहि मनीषिभिः बहुभिः एवम् उक्तम्। अपि च यथा अस्माभिः योगवासिष्ठम् इति प्राप्यते, तत्र तु केवलं नाम अत्र गीतायां भवति नारायणः सः शिक्षकः नाम सः वक्ता, अपि च नरः अर्जुनः तत्र भवति छात्रः शिष्यः, शिष्यस्तेऽहं शाधिमां तां प्रपन्नं सः वदति। परन्तु योगवासिष्ठे अत्र नरः वसिष्ठः भवति, नाम भगवान् वसिष्ठः सः भवति शिक्षकः वक्ता, अपि च रामः छात्रत्वेन तत्र तिष्ठति। एवं रामायणे अपि वेदान्तसम्बन्धता अस्ति। मया तत्र यदा किञ्चित् अनुसन्धानकाले मया प्राप्तं स्वामी चिन्मयानन्द स्वामिनः किञ्चित् वचनं, यत्र सः वदति यत् यः उत्तमज्ञानी भवति तस्य तु रामायणे बहु रुचिर्वर्तते। अस्माभिः अधिकारिणां विषये उक्तं तत्र सः वदति यत् अधमः कथायामेव रमते। यः अधम अधिकारी रामायणकथा एव ज्ञायते, मध्यमस्तु रामस्य आदर्शं शिक्षात्वेन गृह्णाति, अपि च उत्तमज्ञानी तु आनन्दितो भवति, यतोहि तत्र वेदान्ततत्त्वमपि प्राप्यते, सम्पूर्णवेदान्ततत्त्वं पुनः पुनः प्रतिफलति। अधुना अत्र ग्रन्थपरिचये इत्थम् अस्माभिः उक्तं किञ्चित् पूर्वं, परन्तु अत्र अस्य ग्रन्थस्य मुख्यतः किं नाम तत्र स्पेशियालिटी विशेषत्वम् अस्ति तद्विषये किञ्चित् वक्तव्यम्। अयं ग्रन्थः रामायणस्य कथा एव पुनर्वारं विवृणोति, न तावत् अन्यत् बहु किमपि नाम अतिरिच्य न वदति, परन्तु वेदान्ततत्त्वं यदा वक्तव्यं भवति रामायणमुखेन तथा किञ्चित् इतस्ततः वदति। कथम् इति चेत् अस्माभिः तत् किञ्चित् द्रष्टव्यम्। अयं वेदान्तरामायणं तत्र प्रस्तावनाय कविः लेखकः कस्यचन अन्यस्य नाम तत्र अन्यत् किमपि प्रस्तूयते। तत्र घटनामुखः किञ्चित् भिन्नः वर्तते। कथं? यथा सः वदति ब्रह्मवर्ते इति प्रदेशे तत्र ब्रह्मयज्ञार्थं नाम ब्रह्म आलोचनार्थं यथा वयं सभायां ब्रह्मयज्ञमेव कुर्मः, तत्र सभायां सर्वे मनीषिणः राजर्षयः नाम जनकादयः अपि च महादेवादिदेवाः मिलितवन्तः। तत्र वेदपुराणशास्त्रैः तत्र वेदान्ततत्त्वस्य चर्चा भवेत् इति धिया तत्र ते मिलितवन्तः।
तत्रैव कश्चित् मुनिः संवर्तः सः किञ्चित् प्रश्नं पृष्टवान्। किं तत्र उच्यते प्रश्नः? प्रश्नः तैः एवम् उक्तं यत् क्षम्यताम्, को रावणोऽति प्रबलोऽरिहन्ता कः कुम्भकर्णो मदपानमत्तः किं तन्मदं यस्तु सकृत् प्रपीत्वा भवन्ति मत्ता खलु ज्ञानवर्जिताः। तत्र रावणस्य स्वरूपं किं, रावणस्य अहङ्कारस्य कारणं किम् इति मुखेनैव प्रश्नः तत्र आगतः आदौ। कथम् एवम् आगतं? यतोहि वेदान्तः अत्र आनीयः। वेदान्तस्य मुख्यं तत्त्वं किं? तदस्ति जीवब्रह्मणोरैक्यं। यदि सत्यतया जीवब्रह्मणोरैक्यम् अस्ति एव भगवत्पादेन उक्तं यत् श्लोकार्धेन प्रवक्ष्यामि यदुक्तं परमं महत्। श्लोकार्धेन प्रवक्ष्यामि, मम सम्पूर्ण श्लोकोऽपि न इष्यते, अर्धेन एव प्रवक्ष्यामि। यदुक्तं परमं महत् ब्रह्म सत्यं जगन्मिथ्या इति। ब्रह्म सत्यं जगन् इति सत्यमस्ति कथं न ज्ञायते? अहङ्कारात् ज्ञायते। अहङ्कार एव मुख्यं कारणं तत्र अस्माकम् अज्ञानाय। तत्र सत्यदर्शनस्य यः अभावः भवति तत्र कारणं भवति अहङ्कारः। अपि च तस्मिन् समये कः नाम सर्वाधिकः अहङ्कारी वर्तते? रावणः। तस्मात् रावणस्य चरित्रमुखेन तत्र आदौ तत्र प्रश्नः आरभ्यते। एवं क्रमेण तत्र प्रायः सोपानत्रयं गच्छति। रावणस्य लङ्कायाः अपि च अन्यस्य किं स्वरूपं, विभीषणः कः इत्यादि मुखेन तत्र तैः प्रश्नः पृष्टः। ततः अन्यः तत्र मुनयः तत्र उत्तराय प्रवर्तितः। तत्रैव अहं द्वयं नाम वरतन्तु इति मुनिः आसीत्। तत्रैव उत्तरद्वयम् अस्माभिः चर्च्यते। यतोहि तत् मम दृष्ट्या चर्चनीयं, यतोहि तत्र वेदान्ततत्त्वस्य सम्यक् ज्ञानम् अपि च सृष्टिप्रक्रियायाः यद् वेदान्तशास्त्रे किञ्चित् प्रतिपादनं क्रियते तस्य किञ्चित् भिन्नतया प्रतिपादनं दृश्यते। कथम् इति अस्माभिः तर्हि जगत सृष्टि प्रक्रिया वेदांत क्रमेण यथा पंचभूत भागेन तत्र एकैकं कृत्वा द्विधा विधाय च एकैकं प्रथमार्धं द्वितीयं पुनः इत्यादि क्रमेण यथा पंचदश्यां वेदान्तशास्त्रादिषु उक्तं तथा अत्र न उक्तम्। आदौ सृष्टिक्रमम् उक्त्वा तत्र रावणस्य परिचयः क्रियते। किमुक्तं तत्र? यत् आदौ यः कारणपालन लीनतायाः यत् कारणं मुख्य कारणम् ईश्वरः, सः एव तस्य इच्छया एव अत्र जगत सृष्टिर्भवति। कथं भवति? तत् तेजसा एव भवति। केवलं तत्र तेजसा एव न, अपि तु अर्बुदभागेन, तस्य तेजसः अर्बुदभागेन तत्र ब्रह्म विष्णु महेश्वरादि संयुक्तं कीटस्तम्भादिपर्यन्तं भुवनत्रयं तस्य तेजसः अर्बुदभागेन तत् जायते। परन्तु अत्र प्रश्नो भवति यत् भगवान् ईश्वरः स तु सच्चिदानन्दः रूपः अपि च निर्गुणः निर्विकल्पः, तस्य कथम् इच्छा? तत्र उच्यते माया तस्य इच्छा कारणत्वात् तत्र भवति। यतोहि तस्य तेजसः भागद्वयं भवति, एकः पुरुषः, एका प्रकृतिः अथवा स्त्री इति वक्तुं शक्यते। सा शक्तिरूपिणी स्त्री एव अत्र इच्छायाः कारणम्। अपि च यः सगुणो भगवान् पुरुषः भवति सः एव सगुणः भगवान् इति उच्यते। हरिः इति मुनिभिः ज्ञायते, हरिः रामः इति अग्रे उच्यते। ततः सः उक्तवान् यत् ततः सृष्ट्यादिक्रमं वर्णयित्वा तत्र उक्तं यत् अयं यः तेजांशः ततः एव विश्रवा मुनिः जायते, कुलस्त्यादिक्रमेण विश्रवा मुनिः जायते। अपि च ततः तस्य द्वौ पत्नीद्वयं भवति। पत्नीद्वयं तत्र दुर्मतिः
या एका पत्नी भवति सा एव जननी भवति रावणस्य अपि च अन्य पुत्रद्वयस्य अन्येषां राक्षसानाम् अपि च एकायाः कन्यायाः शूर्पणखायाः इति ज्ञायते। परन्तु अत्र रावणः इति कः इति अत्र चरित्ररूपेण न उच्यते। उच्यते यत् मनरूपी रावणः यः भवति सः मनसः रूपमेव रावणः। चरित्रमिति न, मानुषः राक्षसः इति न। राक्षसः इति भवति नाम लक्षणया तत् स्वीकर्तुं शक्यते। सः वदति मनोति प्रबलो जज्ञे स रावण इति स्मृतः परोपतापनं जारत् चौर्म्यमानरवो समम् पानं वैरम विश्वासं चपलं संभ्रमं सदा एतानि दशमूर्धानि मनसो रावणस्य वै रावणस्य अत्र विशेषणक्रमेण तत्र मनसः इति ग्रहणं भवति। तस्मात् अस्य मनसः एव तत्र दशविधा नाम विषयाः वर्तन्ते, मूर्धानि अत्र उच्यन्ते। तस्मादेव दशाननः इति नाम तत्र दीयते। अपि च रावणः रौति इति रावणः इति रोदनं कस्मात्? अज्ञानात्। न तु शङ्करस्य तत्र हिमालयकथा न आनीयते। अपि च मनरूपिणः रावणस्य 20 हस्ताः कथं भवन्ति? दुःख्यत्यागः वियोगभावना ईश्वरात् अभयं निद्रा सदा ग्लानिः कौतुकप्रीतिः स्त्रीरति इत्यादिकं सर्वम् एवं 20 तत्र हस्ताः भवन्ति मनरूपिणः रावणस्य इति अत्र उच्यते। अत्र वेदान्ततत्त्वस्य यत् मुख्यं प्रयोजनम् अज्ञाननिवारणम्, अज्ञाननिवारणेनैव ज्ञानप्राप्तिः, न तु भिन्नतया ज्ञानप्राप्तिः भवति। वेदान्तदिशा अज्ञानं निवर्तते चेत् ज्ञानप्राप्तिः भवति। तत्र अस्यैव मनरूपस्य रावणस्य निधनं करणीयं। केन निधनं करणीयं? भगवता आत्मना, अपर सेल्फ इति द्वारा। गीतायाम् उक्तं यत् उद्धरेत् आत्मनात्मानं नात्मानमवसादयेत्। अतः आत्मना आत्मानं कथम् उद्धरेत्? तत्र उच्यते यत् उच्चतरं यः आत्मा भवति, उच्चतरः आत्मा, तेन निम्नतरस्य आत्मनः तत्र उद्धारः कर्तव्यः। तथैव अत्र मनसः मनरूपस्य रावणस्य निधनं कर्तव्यं, तत्र उद्धारः कर्तव्यः। वस्तुतः केन? न आत्मना, भगवत् स्वरूपः सः आत्मा भवति। तस्मात् अखिल जगतस्य अंशत्वेन वयं यथा तिष्ठामहे तथा मयि एव अस्मासु एव यस्य रामस्य वासः तत् ज्ञात्वा अपि च दुर्वृत्तानां रावणसदृशानां मनसः नाम दुष्टप्रवृत्तीनां ध्वंसः निधनमेव प्रकृतं रामायणत्वेन उच्यते, यच्च अस्माकं जीवनमेव इति शिक्ष्यते अत्र वेदान्तरामायणात् इति उक्त्वा किञ्चित् विवरणम् एवं कृत्वा यथाशक्ति यथामतिः मया विरम्यते, यतोहि प्रायः समयः अपि समाप्तः। ओम शांति शांति शान्तिः। हरिः ओम तत्सत्। धन्यवादः। बहु धन्यवादाः। तत्र स्वल्पपरिचितग्रन्थस्य एवम् अत्र परिचयः सर्वेषां लाभार्थं निश्चयेन भवेदेव अस्य वेदान्तरामायणग्रन्थस्य। अपि च समयस्य विषये अपि भवता एवं साहाय्यं कृतम् इति तदर्थमपि धन्यवादाः।